प्रतिगृह्यता ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः सौभाग्यप्रद्रव्याणि समर्पयामि धूप आपी देवानो ओम ब्रह्मणो शिवमुखमाश्रित्वाहु राजन्यः कृतः ऊर्ध्व तदचेतद्वैश्यः पदव्याग्मुसूत्रो अजायत वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तमा आग्रय सर्वदेवानां धूपोऽयं प्रतिगृह्यता डाबा से धूप स्टिक पकड़ो ने जमणा से भगवान ने धूप आपो ओम धूपम आग्रहपयामि धूपम आग्रहपयामि धूपम आग्रहपयामि बाजू में आपी दो बेन ने એટલે ક્યાં ખોડી દે અધીનો આત્મા ओम चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत ओम भूर्भुवस्व आवाहित स्थापित देवताभ्यो नमो नमः दीपकं संदर्शयामि काजू बदाम एलची काली द्राक्ष तो जमणा हाथमां थोड़ुं पाणी लो ते पाणी खाली कर नाखो ત્રાસમાં આવી રીતે ખાલી કરી નાખો છટકાવ કરો ओम शुद्ध जलेन संप्र आहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा एक चमची पानी ने मूकी जाओ ત્રાસમાં ओम मध्ये पाणी समर्पयामि फरीथी 5 वखत जमाडवाना ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा 4 चमची पाणी ने मूकी जाओ ओम उत्तराभूषणं समर्पयामि ओम हस्तवृक्षालनं समर्पयामि ओम मुखवृक्षालनं समर्पयामि ओम आचमनीय जलं समर्पयामि તમારી વાટકી ભરી ગયો ત્યાં કને ધરાવેલા છે તો બે હાથ જોડી ભગવાનને પ્રાર્થના કરી જવાની ઓમ ભૂર્ભુવસ્વાહિત સ્થાપિત દેવતાભ્યો નમો નમઃ ઋતોફલાનિમ સમર્પયામિ
देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्द यत्र पूर्वे साध्याः सन्ति देवाः। ॐ भूर्भुवस्व आवाहिता स्थापित देवताभ्यो नमो नमः। मंत्रपुष्पाञ्जलिं समर्पयामि। ॐ भूर्भुवस्व आवाहिता स्थापित देवताभ्यो नमो नमः। मंत्रपुष्पाञ्जलिं समर्पयामि। बे काननी बूटी पकड़ी भगवान कने क्षमा यज्ञ मांगी जवानी। ओम भूर्भुवस्व आवाहिता स्थापित देवताभ्यो नमो नमः। क्षमापणं समर्पयामि। एक पाणीनी चमची पकड़ी राखजो। अनेन पूजनेन आवाहित स्थापित देवताः प्रियतां नमः। ओम जाः फलिनिर्जा फल पुष्पादश्च पुष्पिणीः बृहस्पति प्रसूतास्त्वानो मन्त्रन्दगो हसः। ओम हिरण्यगर्भः समवर्तदाग्रे भूतजजातः पतिरेकाशीतः सदाधार पृथिवीन्यामुदयमा कस्मै देवाय हविकाभ्यधेम। वेदना चोखा न बदलो। ओम परिवाजपतिः कविरग्निः व्यन्यक्रमीत तदद्रदादिदा सुखे। ओम युवासुवासा ब्रिगातु श्रेयान् भवति जायमानः तद्धिरास कवयोन्ति स्वध्यो देवशा मनयन्तः। ओम पूर्णाद् विपदा पतसपूर्णा पुनरः पदवचने एव विक्रीणावहारिकं दिग्गुं शतक्रतो। चोखना जयदमानो हिर्भिः हेदमान वरुणैः बुद्धिर्षड्गुं समान आयुहोत्रमौखीः। ओम गुरुभस्मस्मिन् कलशे वरुणं हरिदि वेदान चोखना बुदावो सुप्रतिष्ठिता वरदाः भवतः। एक चंदन चोखा वाळું फूल કરી મૂકી જાય। ओम बम वरुणः नमो नमः। सकलोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। रेतो राखी देना कराठी जो नीचे। एक चंदन चोखा वाळું पुष्प મૂકી દીધું। एक પાણીની ચમચી પકડી રાખો। ओम अनेन पूजनेन भगवता वरुणः प्रियतां नमः। તમારા બંને ગુડા પાછળ વાળી વજ્રાસનમાં બેસી જાય। બેસાય તો યાત્રા હોય अनध्यानध्योगिरिज विष्णुपदानि जाते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मृति भवन्तो ब्रुवन्तो होते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। फरीथी जमीन ऊपर राखी दो। योगिनी विष्णुपदानि जाते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मृति भवन्तो ब्रुवन्तो होते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। ध्यानध्योगिनी विष्णुपदानि जाते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मृति भवन्तो ब्रुवन्तो होते नाजुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। हमारा कपाड़े बोलो तथास्तु यदि प्रतिवचनम। तुम्हारा पत्नी ना कपाड़े तथास्तु यदि प्रतिवचनम। तुम्हारा बन्ने ऊपर एक बार फेरवी नाखो।
ओम दधि कर्णमुहूर्तलग्नादि देवताः प्रियन्ताम् ओम दधि कर्णमुहूर्तसनत्सवरे साधि देवते प्रियन्ताम् दुर्गा पंचल्यो प्रियन्ताम् ओम अग्निप्रोगाः विश्वे देवाः प्रियन्ताम् ओम इन्द्रप्रोगाः मरुद्गणाः प्रियन्ताम् ओम माहेश्वरी प्रोगाः ममात्रः प्रियन्ताम् अरुन्धति प्रोगाः एकपत्न्यः प्रियन्ताम् ओम विष्णु प्रोगाः सर्वे देवाः प्रियन्ताम् ओम ब्रह्म प्रोगाः सर्वे वेदाः प्रियन्ताम् ओम ब्रह्मश्च ब्राह्मणाश्च प्रियताम् ओम श्री सरस्वत्यो प्रियताम् ओम श्रद्धा वेदे प्रियताम् भगवती कात्यायनी प्रियताम् भगवती माहेश्वरी प्रियताम् ओम भगवती सिद्धिकरी प्रियताम् ओम भगवती रिद्धिकरी प्रियताम् ओम भगवती पुष्टिकरी प्रियताम् ओम भगवती तुष्टिकरी प्रियताम् ओम भगवन्तो विघ्न विनायको प्रियताम् ओम सर्वाः कुलदेवताः प्रियन्ताम् ओम सर्वाः ग्राम देवताः प्रियन्ताम्। જે તમારી હાથ ધોવાની થાળી છે ત્યાં કને હાથ રાખો અને 7 ચમચી ગણીને એમાં મૂકી દો। ઓમ હતાશ્ચ બ્રહ્મદ્વિષઃ ઓમ હતાશ્ચ પરિબંધિનઃ ઓમ હતાશ્ચ વિઘ્નકર્તારઃ ઓમ સત્રવઃ પ્રાભવન્તુ ઓમ સામ્યન્તુ ઘોરાણિ ઓમ સામ્યન્તુ પાપાનિ ઓમ સામ્યન્ત્વેતયઃ। ફરીથી ઉપરની થાળી ઓમ શુભાનિ વર્ધન્તામ ओम शुभानि वर्धन्ताम् ओम शिवा हसन्तो ओम शिवा हृदयः सन्तो ओम शिवा उदयः सन्तो ओम शिवा नद्यः सन्तो ओम शिवा गिरयः सन्तो ओम शिवा अतिदयः सन्तो ओम शिवा अग्नयः सन्तो ओम शिवा आहूतयः सन्तो ओम अहोरात्रे शिवेस्ताम् ओम निकामे निकामिनः प्रजन्यो रेखपुरवत्यो नो गलयः प्रत्यन्नान्यो कक्षेमो न कल्पधाम्मा ओम शुक्रांगर बुधबलहस्त शनिश्चराहु केतु सोमसहितादितपुरगः सर्वे ग्रहाः प्रियन्ताम् भगवान नारायणः प्रियन्ताम् भगवान पर्जन्यः प्रियताम् भगवान स्वामी महासेनः प्रियन्ताम् ओम पुराणो वाक्याय यत् पुण्यं ददस्तु ओम यज्ञाय यत् पुण्यं ददस्तु ओम वसत्कारेण यत् पुण्यं ददस्तु प्रातः सूर्योदय यत् पुण्यं ददस्तु तुल्यः कालनवाचयिष्ये वाच्यताम्। બે હાથ જોડી તમારે બ્રાહ્મણ પાસેથી અત્યારે 5 પ્રકારના આશીર્વાદ માંગવાના। સૌ પહેલા કે અમારું પુણ્ય વધે, બીજું અમારું કલ્યાણ થાય, ત્રીજી અમારી વૃદ્ધિ થાય, ચોથું અમને સારું આરોગ્ય પ્રાપ્ત થાય અને પાંચમું કે અમારી ઘરે સારી લક્ષ્મીની પ્રાપ્તિ થાય।
प्रतिदिवो भो ब्राह्मणाः मध्यम चतुर्दिने महाजनाः प्रमाणाय प्रमाणाय मया करिष्यमान् कर्मणः स्वस्ति भवतो आदि सर्वे स्वस्ति आदि सर्वे स्वस्ति आदि सर्वे स्वस्ति प्रतिदिवो भो ब्राह्मणाः वैद्यं चतुर्दिने महाजनान् प्रमाणाय प्रक्षमाणाय मया करिष्यमान् कर्मणः श्रीरस्तो भवन्तु अस्तु श्रीः अस्तु श्रीः अस्तु श्रीः विशेषे पत्नी मामतः